नमो भगवते वासुदेवाय। चतुर्थः स्कन्धः अध द्वाविंशतितमोऽध्यायः। मैत्रेय उवाच जनेषु पप्रगृणस्त्वेवं पृथुं पृथुलविक्रमं तत्रोपजग्मुर्मुनयश्च त्वारसूर्यवर्चसः तांस्तु सिद्धेश्वरान् राजा व्योम्नोऽवतरतोषिजा लोकानपापान् कुर्वत्या सानुगोचष्टलक्षितान् तदर्शनोद्गदान् प्राणान् प्रत्यादित्सुरिबोधितः ससद्दस्यानुगो वैन्य इन्द्रियेशो गुणानिव गौरवाद्यन्द्रिदः सभ्यः प्रश्रयानतकन्दरः विधिवत् पूजयाश्चक्रे गृहीताद्यर्हणासनान् तत्पादशौचसलिलैर्मार्जिताळगबन्धनः तत्र शीलपदामृतम् आचरन् मानयन्निव हाडकासन आसीनान् स्वधिष्ण्ये शिवभागवान् श्रद्धा संयमः संयुक्तः प्रीतप्राहद्भवाग्रजान् पृथुरुवाच अहो आचरितं किं मे मङ्गलं मङ्गलायनाः यस्य वो दर्शनं ह्यासीत् दुर्दर्शानां च योगिभिः किं स तस्य दुर्बलतरम् इह लोके परत्र च यस्य विप्रा प्रसीदन्ति शिवो विष्णुश्च सानुगः नैव लक्षयते लोको लोकान् पर्यटतोऽपि यान् यथा सर्वदृशं सर्व आत्मानं येस्य केतवः धना अपि ते धन्याः साधवो गृहमेधिनः यद्गृहाह्यर्वरां बुद्ध तृणभूमीश्वरावराः व्याळालयद्रुमा वैत्येऽपि अरिक्ताखिलसम्पदः यद्गृहास्तीर्थपादीय पादतीर्थविवर्जिताः स्वागतं वो द्विजश्रेष्ठा यत्व्रतानि मुमुक्षवः चरन्ति श्रद्धया धीरा बाला एव बृहन्ति च कच्चिन्न कुशलं नाथ इन्द्रियार्थार्थवेदिनां व्यसनावाप एतस्मिन् पतितानां स्वकर्मभिः भवत्सु कुशलप्रश्न आत्मा रामेषु नेष्यते कुशलां कुशला यत्र न सन्ति मदिवृत्तयः तदहं कृतविश्रम्भः सुहृदो वस्तपस्विनां सम्पृच्छे भव एतस्मिन् क्षेमकेनाञ्जसा भवेत् व्यक्तमात्मात्मवादात्मा भगवानात्मभावनः स्वानामनुग्रहाये मां सिद्धरूपी चरत्यजः मैत्रेय उवाच हृदोस्तस्तूक्तमाकर्ण्य सारं सुष्टुमिदं मधु स्मयामाम इव प्रीत्या कुमारप्रत्युवाचः सनत्कुमार उवाच साधु पृष्टं महाराज सर्वभूतहितात्मनां भवदा विदुषा चापि साधूनाम् अतिरीदिशि सङ्गमः खलु साधूनाम् उभयेषां च सम्मतः यत्सम्भाषणसम्प्रश्नः सर्वेषां वितनोति शम् अस्य देवराजन् भवतो मधुद्विषः पादारविन्दस्य गुणानुवादने रतिर्दुरापा विदुनोति नैष्टिकी कामं कषायं मलमन्दरात्मनः शास्त्रेष्वियानेव सुनिश्चितो नृणां क्षेमस्य सद्रग्विमृशेषु हेतुः असङ्ग आत्मव्यतिरिक्त आत्मनि दृढारक्तिर्ब्रह्मणि निर्गुणे च या सा श्रद्धया भगवद्धर्मचर्यया जिज्ञासयाध्यात्मिकयोगनिष्ठया योगेश्वरोपासनया च नित्यं पुण्यश्रवकथया पुण्यया च अधेन्द्रियारामसगोष्ठ्यतृष्णया तत्सम्मदानाम परिग्रहेण च विविक्तरुच्या परितोष आत्मन् विना हरेर्गुणपीयूषपानात् अहिंसया पारमहंस्य चर्यया स्मृत्या मुकुन्दाचरित्याग्रधीदुनाम् यमैरमाकैर्मन्निया ऐष्याप्यनिन्दया निरीकया दैत्यदिशया च
हरेर्मुहुत्सत्तत्पकर्णपूर गुणाभिधानेन विजृम्भमाणयां भक्त्या ह्यसङ्गसदसत्यनात्मनि स्या निर्गुणे ब्रह्मणि चांसारथिः यदा रतिर्ब्रह्मणि नैष्टिकी पुमाम् आचार्यवानाग्नविरागरं हसां दहत्य वीर्यं हृदयं जीवकोशं पञ्चात्मकं योनिमिवोथितोऽग्निः दग्धाशयो मुक्तसमस्ततद्गुणो नैवात्मनो बहिरन्तर्विचष्टे परात्मनोर्यद्यवदानं पुरस्तात् स्वप्ने यदा पुरसत्तद्विनाशे आत्मानिन्द्रियार्थं च परं यदुभयोरपि सत्याशय उपाधव्यै पुमान् पश्यति नान्यदा निमिते सति सर्वत्र जलादावविपूरुषः आत्मनश्च परस्यापि भिदां पश्यति नान्यदा इन्द्रियैर्विषयाकृष्टैरक्षिप्तं ध्यायतां मनः चेतनां हरदे बुद्धेः स्तम्भस्थोऽयमिव प्रहाद भृश्यत्यनुस्मृतिश्चित्तं ज्ञानभ्रंशस्मृतिक्षये तद्रोधं कवयः प्राहुर् आत्मापह्नवमात्मनः नादपरतरो लोके पुंसः स्वार्थ्यव्यतक्रमः यदद्यन्यस्य प्रेयस्त्वम् आत्मनः स्ववृत्तिमाद् अर्थेन्द्रियार्थाभिध्यानं सर्वार्थापहनो नृणां भ्रंशितो ज्ञानविज्ञानात् एनाविशदि मुख्यतां न कुर्यात् कर्हिचित् सङ्गं तमस्त्रीव्रं तितीरिषुः धर्मार्थकाममोक्षाणां यदन्त्यन्तविघातकम् तत्राभिमोक्ष एवार्थ आत्यन्तिकयेष्यते त्रैवर्ग्योऽर्थो यदो नित्यं कृदान्तभयसंयुतः परे वरे च ये भावा गुणव्यधिकरादनु न तेषां विद्यते क्षेमम् ईश विध्वंसिताशिषां तत्त्वं नरेन्द्र जगात्मद तत्सुदाशां च देहेन्द्रियासु दिशणात्मभिरावृतानां यक्षेत्रविक्तपतया हृदि विश्वङ्गाभिः प्रत्यक्षकास्ति भगवास्यमेवैः सोम्नि यस्मिन्निदं सदसदात्मतया विभाति माया विवेकविदुदिस्रजिवाहि बुद्धिः तं नित्यमुक्तपरिशुद्धविबुद्धतत्त्वं प्रत्यूढकर्मकलिलप्रकृतिं प्रपद्ये यत्पादपङ्कजपलाशविलासभक्त्यां कर्माशयं ग्रथितमुद्ग्रणयन्ति सन्दकं तद्विन्नरिक्तमदयो यदयोऽपि रुद्ध सोत्रो गणा समरणं भज वासुदेवं कृच्छ्रो महानिकभवार्णमवप्लवेशां षड्वर्गणनक्रसुखेन तिरीदशन्ति तत्त्वं हरेर्भगवतो भजनीयमङ्घ्रिं कृत्वोडूपं व्यसनमुत्तर दुस्तरार्णं मैत्रेय उवाच स एवं ब्रह्मपुत्रेण कुमारेणात्ममेधसा दर्शिदात्मगतिः सम्यक् प्रशस्योवाच तं नृपः राजोवाच कृतो मेऽनुग्रहः पूर्वं हरिणार्थानुकम्बिना तमापादयितुं ब्रह्मन् भगवन् यूयमागताः निष्पादितश्च कर्स्यान्येन भगवद्भिर्कृणानुभिः साधुचिष्टं किमे सर्वात्मा आत्मना सह किं वद प्राणादरो सुधा ब्रह्मन् गृहाश्च सपरिच्छदाः राज्यं बलं मकीकोश इति सर्वं निवेदितं सैनापत्यं च राज्यं च दण्डनेतृत्वमेव च सर्वलोकाधिपत्यं च वेदशास्त्रविदर्हति स्वमेव ब्राह्मणो भुङ्क्ते स्वं वस्ते स्वं ददाति च तस्यैवानुग्रहेणानं भुञ्जते क्षत्रदियादयः यैरिदृशि भगवतो गतिरात्मवादे एकान्ततो निगमिभिः प्रतिपादितानः तुष्यन्द्वभद्रकरुणा स्वकृतेन नित्यं को नाम तत्प्रकृतरोति विनोदपात्रं मैत्रेय उवाच त आत्मयोगपदय आदिराजेन पूजिताः शीलं तदीयं शंसन्द के भुवमिनिष्टदं नृणाम् वैन्यस्तु दुर्यो महतां संस्थित्याध्यात्मशिक्षया आबत्कामविवामात्मं मेन आत्मन्यवस्थितः कर्माणि च यथा कालं
यथा देशं यथा बलं यथोचितं यथा वित्तम् अकरोत् ब्रह्म सात्कृतं फलं ब्रह्मणि विन्यस्य निर्विशङ्कसमाहितः कर्माध्यक्षं च मान्वान आत्मानं प्रकृते परं गृहेषु वर्तमानोऽपि स साम्राज्यश्रियान्वितः नासज्जतेन्द्रियार्थेषु निरहं मदिरर्कवत् एवमध्यात्मयोगेन कर्माण्यनुसमाचरन् पुत्रानुत्पादयामास पञ्चाशिच्यात्मसम्मदान् विजिषात्वं धूम्रशेषं हर्यश्चन्द्रविणं वृकं सर्वेषां लोकपालानां ददारैकपृथुर्गुणान् गोपीठाय जगत्सृष्टेः काले स्वे स्वेच्युतात्मकः मनोवाग्वित्तिभिः सौम्य गुणैः संरजयन् प्रजाः राजेत्यधाधानमधेयं सोमराज इवापरकां सूर्यवद्विसृजन् गृह्णन् प्रदपंश्च भुवो वसु दुर्धर्षतेश्च वेसाक्मेर्महेन्द्र इव दुर्जयः तिदिक्षया दरित्रीव धौरिवाभीषदो नृणां वर्षति स्म यथा कामं पर्जन्य इव तगर्पयन् समुद्र इव दुर्बोधः सत्त्वेनाचलराडिव धर्मराडिव शिक्षायाम् आश्चर्ये हिमवानिव कुबेर इव कोशाढ्यो गुप्तार्थो वारुणो यथा मातिरश्वेव सर्वात्मा बलेन सह सौजसाम् आभिषह्यतया देवो भगवान् भूधराडिव कदर्प इव सौन्दर्ये मनस्वी मृगराडिव वात्सल्ये मनुवनृणां प्रभुत्वे भगवानजः बृहस्पतिर्ब्रह्मवादे आत्मवत्त्वे स्वयं हरिः भक्त्या योरुरुप्रेषु विश्वक्सेनानुवर्तिषु ह्रिया प्रश्ययशीलाभ्याम् आत्मतुल्यपरोद्यमे कृत्योदद्विगीतयः पुंभिर्त्रैलोक्यत्तत्र तत्र प्रविष्टकर्णरन्ध्रेषु स्त्रीणां राम सदामिव इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुर्चरिते द्वाविंशतितमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते।